ओम श्री गुरुभ्यो नमः। ओम श्री हरिहर पुत्राय नमः। शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अस्य श्री हरिहर पुत्र सहस्रनामस्तोत्र महामंत्रस्य अर्धनारीश्वर ऋषिः अनुष्टुप् छन्दः श्री हरिहर पुत्रो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्री हरिहर पुत्र प्रसाद सिद्ध्यर्थे सहस्रनाम जपे विनियोगः। ह्रां अंगुष्ठाभ्याम नमः। ह्रीं तर्जनीभ्याम नमः। ह्रूं मध्यमाभ्याम नमः। ह्रैं अनामिकाभ्याम नमः। ह्रौं कनिष्ठिकाभ्याम नमः। ह्रः करतलकरपृष्ठाभ्याम नमः। ह्रां हृदयाय नमः। ह्रीं शिरसे स्वाहा। ह्रूं शिखायै वषट्। ह्रैं कवचाय हुं। ह्रौं नेत्रत्रयाय वौषट्। ह्रः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् आश्याम कोमल विशालतनुं विचित्र वासोवसानम् अरुणोत्पलदामहस्तम् उत्तुंगरत्नमकुटम् कुटिलाग्रकेशम् शास्तारम् इष्टवरदम् शरणम् प्रपद्ये। लं पृथिव्यात्मने गंधम् समर्पयामि। हम आकाशात्मने पुष्पैः पूजयामि। यं वायुवात्मने धूममाघ्रापयामि। रं अग्न्यात्मने दीपं दर्शयामि। वं अमृतात्मने अमृतं महानैवेद्यं निवेदयामि। सं सर्वात्मने सर्वोपचार पूजां समर्पयामि। स्तोत्रं शिवपुत्र त्रो महातेजा शिवकार्यधुरंधरः शिवप्रदशिवज्ञानी शैवधर्मसुरक्षितः शंखधारी सुराध्यक्षः चंद्रमौली सुरोत्तमः कामेश कामतेजस्वी कामादिफलसंयुतः कल्याण कोमलांगश्च कल्याणफलदायकः करुणाब्धिकर्मदक्षः करुणारससागरः जगत्प्रियो जगद्रक्षो जगदानन्ददायकः जयादिशक्तिसंसेव्यो जनाह्लादो जिगीषुकः जितेन्द्रियो जितक्रोधो जितदेवारिसङ्घकः जैमिन्यादिमुनिसेव्यो जरामरणनाशकः जनार्दनसुतो ज्येष्ठो ज्येष्ठादिगणसेवितः जन्महीनो जितामोहो जनकेनाभिपूजितः परमेष्ठी पशुपतिः पंकजासन पूजितः पुरहंता पुरत्राता परमैश्वर्यदायकः पवनादिसुरैः सेव्यः पञ्चब्रह्मपरायणः पार्वतीतनयो ब्रह्मा परानन्दः परात्परः ब्रह्मिष्ठो ज्ञाननिरतः गुणागुणनिरूपकः गुणाध्यक्षो गुणनिधिः
गोपालेनाभिपूजितः गोरक्षको गोधनश्च गजारूढो गजप्रियः गजग्रीवो गजस्कन्धो गभस्तिगोपतिः प्रभुः ग्रामपालो गजाध्यक्षो दिग्गजेनाभिपूजितः गणाध्यक्षो गणपतिः गवाम्पतिरहर्पतिः जठाधरो जलनिभो जैमिन्यैरभिपूजितः जलन्धरनिहन्ता च शोणाक्षशोणवाससः सुराधिपो शोकहन्ता शोभाक्षसूर्यतेजसः सुरार्चितसुरैर्वन्द्यशोणाङ्गशल्मलीपतिः सज्ज्योतिश्शरवीरघ्नः शरश्चन्द्रनिभाननः सनकादिमुनिध्येयः सर्वज्ञानप्रदो विभुः हलायुधो हंसनिभो हा हा हू हू मुखस्तुतः हरिर्हरप्रियो हंसो हर्यक्षासनतत्परः पावनः पावकनिभो भक्तपापविनाशनः भसिताङ्गो भयत्राता भानुमान् भयनाशनः त्रिपुण्ड्रधारी त्रिनयनः त्रिपुण्ड्राङ्कितमस्तकः त्रिपुरघ्नो देववरो देवारिकुलसंहृतः देवसेनाधिपस्तेजः तेजोराशिर्दशाननः दारुणो दोषहन्ता च दोर्दण्डो दण्डनायकः धनुष्पाणिः धराध्यक्षो धनिको धर्मवत्सलः धर्मज्ञो धर्मनिरतो धनुःशास्त्रपरायणः स्थूलकर्णस्थूलतनुः स्थूलाक्षो स्थूलबाहुकः तनुत्तमस्तनुत्राणः तारकस्तेजसाम्पतिः। योगीश्वरो योगनिधिः योगिनो योगसंस्थितः मन्दारवाटिको मत्तो मलयाचलवासभूः मन्दारकुसुमप्रख्यो मन्दमारुतसेवितः महाभासो महावक्षा मनोहरमदार्चितः महोन्नतो महाकायो महानेत्रो महाहनुः मरुत्पूज्यो मानधनो मोहनो मोक्षदायकः मित्रो मेधा महौजस्वी महावर्षप्रदायकः भाषको भाष्यशास्त्रज्ञो भानुमत् भानुतेजसः भवानीपुत्रकोऽभिषक् भवतारणकारणः नीलाम्बरो नीलनिभो नीलग्रीवो निरञ्जनः नेत्रत्रयो निषादज्ञो नानारत्नोपशोभितः रत्नप्रभो रमापुत्रो रमया परितोषितः राजसेव्यो राजधनो रणदोर्दण्डमण्डितः रमणो रेणुकासेव्यो रजनीचरदारणः ईशानयिभराट् सेव्य ईषणात्रयनाशनः इडावासो हेमनिभो हैमप्राकारशोभितः हरिहरात्
ആത്മജോഹംസോ ഹയഗ്രീവോ ഹയപ്രിയഃ ഹാടകസ്ഫടിക പ്രഖ്യോ ഹംസാരൂഢേന സേവിതഃ വനവാസോ വനാധ്യക്ഷോ വാമദേവോ വരാനനഃ വൈവസ്വതപതിർവിഷ്ണുഃ വിരാട്രൂപോ വിശാലവാൻ വേണുനാദോ വരഗ്രീവോ വരാഭയകരാൻവിതഃ വർച്ചസ്വീ വിപുലഗ്രീവോ വിപുലാക്ഷോ വിനോദവാൻ വൈണവവനവാസശ്ച വാമദേവേന സേവിതഃ വേത്രഹസ്തോ വേഷനിധിഃ വംശദേവോ വരാംഗകഃ ഹ്രീങ്കാരോ ഹ്രീമനാഹൃഷോ ഹിരണ്യോ ഹേമസംഭവഃ ഹുതാശോ ഹുതനിഷ്പന്നോ ഹുങ്കാരകൃതി സുപ്രഭുഃ ഹവ്യവാഹോ ഹവ്യകരശ്ച അട്ടഹാസോപരാഹതഃ അണുരൂപോ രൂപകരശ്ച അജരോ തനുരൂപകഃ ഹംസമന്ത്രശ്ച ഹുതഭുക് ഹേമാംബരസുലക്ഷണഃ നീപപ്രിയോ നീലവാസാഃ നിധിപാലോ നിരാതപഃ ക്രോഡഹസ്തസ്തപസ്ത്രാതാ തപോരക്ഷസ്തപാഹ്വയഃ മൂർധഭിഷക്തോ മാനധനോ മന്ത്രരൂപോ മൃഡോ മനുഃ മേധാവീ മേധസോ മുഷ്ണുഃ മകരോ മകരാലയഃ മാർത്താണ്ഡോ മഞ്ജുകേശശ്ച മാസപാലോ മഹൗഷധിഃ ശ്രോത്രിയഃ ശോഭമാനശ്ച സവിതാ സർവദേശികഃ ചന്ദ്രഹാസഃ ശമഃശക്തഃ ശശിഭാസഃ സമാധികഃ സുദന്തഃ സുകപോലശ്ച ഷഡ്വർണഃ സമ്പദോധിപഃ ഗരലക്കാലകണ്ഠശ്ച ഗോനേതാ ഗോമുഖപ്രഭുഃ കൗശികക്കാലദേവശ്ച ക്രോശകക്രൗഞ്ചഭേദകഃ ക്രിയാകരകൃപാലുശ്ച കരവീരകരോരുഹഃ കന്ദർപ്പദർപ്പഹാരീ ച കാമദാതാ കപാലകഃ കൈലാസവാസോ വരദോ വിരോചനോ വിഭാവസുഃ ബഭ്രുവാഹോ ബലാധ്യക്ഷോ ഫണാമണി വിഭൂഷണഃ സുന്ദരസുമുഖസ്വച്ഛഃ സഭാസച്ച സഭാകരഃ ശരനിവൃത്തഃ ശങ്കാപ്തഃ ശരണാഗതപാലകഃ തീക്ഷ്ണദംഷ്ട്രോ ദീർഘജിഹ്വഃ പിംഗളാക്ഷഃ പിശാചഃ അഭേദ്യശ്ചാംഗദാഢ്യശ്ച ഭോജപാലോഥ ഭൂപതിഃ ഗൃധ്രനാസോ വിഷഹ്യശ്ച ദിഗ്ദേഹോ ദൈന്യദാഹകഃ ബടബാപൂരിതമുഖോ വ്യാപകോ വിഷമോചകഃ ഹസന്തഃ സമരക്രുദ്ധഃ പുംഗവഃ പങ്കജാസനഃ വിശ്വദർപ്പോ നിശ്ചിതാഗ്ന്യോ നാഗാഭരണഭൂഷിതഃ ഭരതോ ഭൈരവാകാരോ ഭരണോ വാമനക്രിയഃ സിംഹാസ്യഃ സിംഹരൂപശ്ച സേനാപതിഃ സകാരകഃ സനാതനഃ സിദ്ധരുചിഃ സിദ്ധധർമ്മപരായണഃ ആദിത്യരൂപ ആപത്ഘ്നഃ അമൃതാംബോധിവാസഭൂഃ യുവരാജോ യോഗിവര്യ ഉഷസ്തേജാ ഉഡുപ്രഭുഃ
देवादिदेवो दैवज्ञः ताम्राष्टस्ताम्रलोचनः पिङ्गलाक्षः पिञ्छचूडः फणामणिविभूषितः भुजङ्गभूषणो भोगो भोगानन्दकरो भयः पञ्चहस्तेन सम्पूज्यः पञ्चबाणेन सेवितः भवः शर्वो भानुमयः प्राजापत्यस्वरूपकः स्वच्छन्दश्छन्दशास्त्रज्ञो दान्तो देवमनुप्रभुः दशभुक्चदलाध्यक्षो दानवानां विनाशनः सहस्राक्षशतनिष्पन्नः शतानन्दः समागमः गरुडाद्रिवासो गम्भीरो गन्धग्राहो गणेश्वरः गण्डकावासो गोमेधो गोकुलैः परिवारितः परिवेशः पदज्ञानी प्रियङ्गुद्रुमवासकः गुहावासो गुरुवरो वन्दनीयो वदान्यकः वृत्ताकारो वेणुपाणिः वीणादण्डधरो हरः हैमिल्यो होत्रुसुभगो होत्रज्ञश्चौजसाम्पतिः पवमानः प्रजातन्तु प्रदोदण्डविनाशनः निमील्यो निमिषार्धज्ञो निमिषाकारकारणः लिगुडाभो लिडाकारो लक्ष्मीवन्द्यो वरप्रभुः इडाज्ञः पिङ्गलावासः सुषुम्नामध्यसम्भवः भिक्षाटनो भीमवर्च वरकीर्तिः सभेश्वरः वाचातीतो वरनिधिः परिवेत्ता प्रमाणकः अप्रमेयो निरुद्धश्च अनन्तादित्यवर्चसः वेषप्रियो विषग्राहो वरदानकरोत्तमः विपिनो वेदसारश्च वेदान्तैः परितोषितः वक्रागमो वक्रवाचो बलदाता विमानवान्। वज्रकान्तो वंशवरो वटुरक्षाविशारदः वप्रक्रीडो विप्रपूज्यो वेलाराशिश्च लालकः क्रोडास्य क्रोडनेत्रश्च कोलाहलः कपालभृत् कञ्जरीटो मञ्जुवासाः क्रियमाणः क्रियाप्रदः क्रीडानाथः कीलहस्तः क्रोशमानः कुलान्तकः खनको होतृभागश्च खवासः खचरखगः गणको गुणनिर्दुष्टो गुणात्यागकुशाधिपः पाटलः पत्रधारी च पालाशः पुत्रवर्धनः पितृसच्चरितः पेष्टुः पापभस्मा पुनः शुचिः फालनेत्रः फुल्लकेशः फुल्लकल्हारभूषितः फणिसेव्यः पट्टभद्रः पटुर्वाग्मीवयोधिकः चोरनाट्यश्चोरवेषः चोरघ्नश्चौर्यवर्धनः चञ्चलाक्षश्चामरको मरीचिर्मन्दगामिकः मृडाभो मेषवाहश्च मैथिल्यो मोचको मनः मनुरूपो मन्त्रदेवो मन्त्रराशिर्महादृढः स्थूपिज्ञो धनदाता च देववन्द्यश्च तारणः
यज्ञप्रियो यमाध्यक्षो इभक्रीड इभेक्षणः दधिप्रियो दुराधर्षो दारुपालो दनूजः दामोदरो दामधरो दक्षिणामूर्तिरूपकः शची पूज्य शंखकर्णः चंद्रचूडो मनुप्रियः। गुडरूपो गुडाकेशः कुलधर्मपरायणः कालकंठो गाढगात्रो गोत्ररूपः कुलेश्वरः आनन्दभैरवाराध्यो हयभेदफलप्रदः दध्यन्नासक्तहृदयो गुडान्नप्रीतमानसः घृतान्नासक्तहृदयो गौराङ्गो गर्वभञ्जकः गणेशपूज्यो गगनो गणानां पतिगर्जितः चद्महीनः शशिरदः शत्रूणां पतिरङ्गिराः चराचरमयः शान्तः शरभेशशतातपः वीराराध्यो वक्रगमो वेदाङ्गो वेदसञ्चरः पर्वतारोहणः पूषा परमेशः प्रजापतिः भावज्ञो भवरोगघ्नो भवसागरतारणः चिदग्निदेहश्चिद्रूपः चिदानन्दश्चिदाकृतिः नाट्यप्रियो नरपतिः नरनारायणार्चितः निषादराजो निहारो नेष्ठा निष्ठुरभाषणः निम्नप्रियो नीलनेत्रो नीलाङ्गो नीलकेशकः सिंहाक्षः सर्वविघ्नेशः सामवेदपरायणः सनकादिमुनिध्येयः शर्वरीशः षडाननः सुरूपस्सुलभस्वर्गः शचीनाथेन पूजितः काकिनः कामदहनो दग्धपापोधराधिपः दामग्रन्थी शतस्त्रीशः तन्त्रीपालश्च तारकः। ताम्राक्षस्तीक्ष्णदंष्ट्रश्च तिलभोज्यस्तिलोदरः माण्डुकर्णो मृडाधीशो मेरुवर्णो महोदरः मार्ताण्डभैरवाराध्यो मणिरूपो मरुद्वहः माषप्रियो मधुपानो मृणालो मोहिनीपतिः महाकामेशनयनो माधवो मदगर्वितः मूलाधाराम्बुजावासो मूलविद्यास्वरूपकः स्वाधिष्ठानमयस्वस्थः स्वस्तिवाक्यश्रुवायुधः मणिपूराब्जनिलयो महाभैरवपूजितः अनाहताब्जरसिको ह्रीङ्काररसपेशलः भ्रूमध्यवासो भ्रूकान्नो भरद्वाजेन पूजितः सहस्राराम्बुजावासः सविता सामवाचकः मुकुन्दश्च गुणातीतो गुणपूज्यो गुणाश्रयः धन्यश्च धनभृद्दाहो धनदानकराम्बुजः महाशयो महातीतो मायाहीनो मदर्चितः माठरो मोक्षफलदो मद्वैरिकुलनाशनः पिङ्गलः
पिंछचूडश्च पिशिताश पवित्रकः पायसान्न प्रियपर्व पक्षमास विभाजकः वज्रभूषो वज्रकायो विरिंचो वरवक्षसः विज्ञानकलिका बृंदो विश्वरूप प्रदर्शकः दंभघ्नो दमघोषघ्नो दासपालत्तपौजसः द्रोणकुंभाभिषिक्तश्च द्रोहिनाशस्तपातुरः महाधीरेन्द्रवरदो महासंसारनाशनः लाकिनीहाकिनीलब्धो लवणाम्भोधितारणः काकिनकालपाशघ्नः कर्मबन्धविमोचकः मोचको मोहनिर्भिन्नो भगाराध्यो बृहत्तनुः अक्षयो क्रूरवरदो वक्रागमविनाशनः डाकिनः सूर्यतेजस्वी सर्वभूषश्च सद्गुरुः स्वतन्त्रः सर्वतन्त्रेषो दक्षिणामूर्तिरूपकः चित्सदानन्दकलिकः प्रेमरूपप्रियङ्करः मिथ्याजगदधिष्ठानो मुक्तिदो मुक्तिरूपकः मुमुक्षुकर्मफलदो मार्गदक्षोऽथ कार्मणः महाबुद्धो महाशुद्धः शुकवर्णः शुकप्रियः सोमप्रियः सुरप्रीतः पर्वाराधनतत्परः अजपो जनहंसश्च हलपाणिप्रपूजितः अर्चिवर्चसो वाग्मी वीरवेशो विधुप्रियः लास्यप्रियो लयकरो लाभालाभविवर्जितः पञ्चाननः पञ्चगुरुः पञ्चयज्ञफलप्रदः परशुहस्तः पावकेशः पर्जन्यसमगर्जितः पापारिः परमोदारः प्रजेशः पङ्कजाशनः नष्टकर्मा नष्टवैर इष्टसिद्धिप्रदायकः नागाधीशो नष्टपापः इष्टनामविधायकः सामरस्योप्रमेयश्च पाषण्डी पर्वतप्रियः पञ्चकृत्यः परोपेतः पञ्चपञ्चातिशायिकः पद्माक्षः पद्मवदनः पावकाभः प्रियङ्करः कार्तस्वराङ्गो गौराङ्गो गौरीपुत्रो गणेश्वरः आश्लिष्टश्लिष्टवपुषः शीतांशुशुभदीधितिः दक्षध्वंसो दक्षकरो वरकात्यायनीसुतः सुमुखो मार्गणो गर्भो गर्वभङ्गकुशासनः कुलपालपतिश्रेष्ठः पवमानप्रजाधिपः दर्शप्रियो दर्विकारो दीर्घकायो दिवाकरः भेरीनादप्रियो बृन्दो बृहत्सेनो सुपालकः सुब्रह्मा ब्रह्मरसिको रसज्ञो रजताद्रिभाः तिमिरघ्नो मिहिराभो महानीलसमप्रभः श्रीचन्दनविलिप्ताङ्गः श्रीपुत्रश्रीतरुप्रियः लाक्षावर्णोलसत्कर्णो रजनीध्वंसि सन्निभः बिन्दुप्रियोऽम्बिकापुत्रो बैन्दवो बलनायकः
आपन्नतारकस्तप्तः तप्तकृच्छ्रपलप्रदः मरुद्भृधो महाखर्वः चिरावासशिखिप्रियः आयुष्माननघोदूत आयुर्वेदपरायणः हंसश्च परमो हंसः अवधूताश्रमप्रियः आशुवेगोश्वहृदयो हयधैर्यफलप्रदः सुमुखो दुर्मुखो विघ्नो विघ्नो विघ्नविनाशनः आर्यानाथोर्ममाभासः फल्गुनः पार्वतीप्रियः अरातिघ्नो घनग्रीवो ग्रीष्मसूर्यसमप्रभः किरीटीकल्पशास्त्रज्ञः कल्पानलविधायकः ज्ञानविज्ञानफलदो विरिञ्चारिविनाशनः वीरमार्ताण्डवरदो वीरबाहुश्च पूर्वजः वीरसिंहासनो विज्ञो वीर्यकार्योऽस्त्रदानवः नरवीरसुहृद्भ्राता नागरत्नविभूषितः वाचस्पतिः पुरा रातिः संवर्तः सभरेश्वरः उरुवाग्म्यप्युमापुत्रः उडुलोकसुरक्षकः शृङ्गाररससम्पूर्णः सिन्दूरतिलकाङ्कितः कुङ्कुमाङ्कितसर्वाङ्गः कालिकेयविनाशनः मत्तनागप्रियो नीतो नागगन्धर्वपूजितः सुस्वप्नबोधको बोधो गौरी दुःस्वप्ननाशनः चिन्ताराशिपरिध्वंसी चिन्तामणिविभूषितः चलाचलजगत्स्रष्टा चलत्कुण्डलकर्णयुग् मुकुरास्यो मूलनिधिः निधिद्वयनिषेवितः नीराजनप्रीतमना नीरनेत्रोनयप्रदः केदारेश किरातश्च कालात्मा कल्पविग्रहः। कल्पान्तभैरवाराध्यः काकपत्रशरायुधः कलाकाष्ठास्वरूपश्च ऋतुवर्षादिमासवान् दिनेशमण्डलावासो वासवेन प्रपूजितः बहुलस्तम्भकर्मज्ञः पञ्चाशद्वर्णरूपकः चिन्ताहीनश्चिदाक्रान्तः चारुपालो बलायुधः बन्धूककुसुमप्रख्यः परगर्वविभञ्जनः विद्वत्तमो विराधघ्नः सचित्रश्चित्रकर्मकः सङ्गीतलोलुपमनाः स्निग्धगम्भीरगर्जितः तुङ्गवक्त्रस्तवरसः चाभ्राभो भ्रमरेक्षणः लीलाकमलहस्ताब्जो बालकुन्दविभूषितः लोध्रप्रसवशुद्धाभः शिरीषकुसुमप्रियः त्रासत्राणकरस्तत्त्वः तत्त्ववाक्यार्थबोधकः वर्षीयांश्च विधातव्या वेदान्तप्रतिपादकः मूलभूतो मूलतत्त्वो मूलकारणविग्रहः आदिनाथोऽक्षयफलपाणिर्जन्मपराजितः गानप्रियः गानलोलः महेशो विज्ञमानसः गिरिजास्तन्यरसिको गिरिराजवरसुतः
पीयूष कुंभहस्ताब्जः पाशात्यागश्चिरन्तनः सुधा लाल सुवक्त्राब्जः सुरद्रुमफलेप्सितः रत्नहाटकभूषाङ्गो रावणादिप्रपूजितः कनत्कालेश सुप्रीतः क्रौञ्चगर्वविनाशनः अशेषजनसम्मोहः आयुर्विद्याफलप्रदः अवबद्धतु कूलाङ्गो हारालङ्कृतकन्धरः केतकीकुसुमप्रीतः कलभैः परिवारितः केकाप्रियकार्तिकेयः सारङ्गनिनदप्रियः चातकालापसन्तुष्टः चमरीमृगसेवितः आम्रकूटाद्रिसञ्चारः आम्नाय फलदायकः अक्षसूत्रधृतपाणिः अक्षिरोगविनाशनः मुकुन्दपूज्यो मोहाङ्गो मुनिमानसतोषितः तैलाभिषिक्तसुशिराः तर्जनी मुद्रदर्शनः तटातकामनः प्रीतः तमोगुणविनाशनः अनामयो ह्यनादर्श अर्जुनाबहुतप्रियः षाड्गुण्यपरिसम्पूर्णः सप्ताश्वादिग्रहैः स्तुतः वीतशोकप्रसादज्ञः सप्तप्राणवरप्रदः सप्तार्चिश्च त्रिनयनः त्रिवेणीफलदायकः कृष्णवर्मा वेदमुखो दारुमण्डलमध्यगः वीरनूपुरपादाब्जो वीरकङ्कणपाणिमान् विश्वमूर्तिः शुद्धमुखः शुद्धभस्मानुलेपनः शुम्भध्वंसिनि सम्पूज्यो रक्तकुम्भकुलान्तकः निषादादिस्वरप्रीतो नमस्कारफलप्रदः भक्तारी पञ्चतादायी सज्जीकृतशरायुधः अभयङ्करमन्त्रज्ञः कुब्जिकामन्त्रविग्रहः धूम्रास्त्र उग्रतेजस्वी दशकण्ठविनाशनः आशुगायुधहस्ताब्जो गदायुधकराम्बुजः पाशायुधसुपाणिश्च कपालायुधसद्भुजः सहस्रमूर्धवदनो सहस्रद्वयलोचनः नानाहेतिर्धनुष्पाणिः नानास्ति भूषणप्रियः आश्यामकोमलतनुः आरक्तापाङ्गलोचनः द्वादशाः क्रतुप्रीतः पौण्डरीकफलप्रदः आप्तोर्यामक्रतुमयः चायनादिफलप्रदः पशुबन्धफलदाता वाजपेयात्मदैवतम् आब्रह्मकीटजननावनात्मा चम्पकप्रियः पशुपाशविभागज्ञः पतिज्ञानप्रदायकः कल्पेश्वरः कल्पवर्यो जातवेदः प्रभाकरः कुम्भेश्वरः कुम्भपाणिः कुङ्कुमाक्तललाटकः शिलीध्रपत्रसङ्काशः सिंहवक्त्रप्रमर्दनः कोकिलध्वनिताकर्णी कालनाशनतत्परः नैयायिकमतघ्नश्च बौद्धसङ्घविनाशनः हेमाब्जादृतपाणिश्च
होम संतुष्ट मानसः पितृयज्ञस्य फलदः पितेव जनरक्षकः पदादिकर्मनिरतः पुरुषताज्यप्रदायकः महासुरवधोद्युक्तः स्वस्त्रप्रत्यस्त्रवर्षकः महावर्षतिरोधानो नागादृतकराम्बुजः नमः स्वाहा वषट्स्रौषट् पल्लवप्रतिपादकः मिहिरसदृशग्रीवो मिहिरसदृशस्तवः तन्त्रीवादनहस्ताग्रः सङ्गीतप्रियमानसः चिदं समुकुरावासो मणिकूटाद्रिसञ्चरः लीलासञ्चारतनुकः लिङ्गशास्त्रप्रवर्तकः राकेन्द्युदितिसम्पन्नः यागकर्मफलप्रदः मैनाकगिरिसञ्चारः मधुवंशविनाशनः तालखण्डपुरावासः तमालनिभतेजसः इति श्री हरिहरपुत्र सहस्रनाम स्तोत्रं संपूर्णम्। नमस्कार श्लोकाः लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मत्शत्रुविनाशनम् अस्मत्इष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्ड्येशवंशतिलकं केरले केळिविग्रहं आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां शबरीश्वर। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितं अविहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धेहे धर्मशास्त्रु नमस्ते। ॐ हरिहरपुत्राय नमः।